प्रदक्षिणविधि स्तोत्राणि सेवा गिरो। यद्यत् कर्म करोमि तत्त्वदखिलं शम्भो तवाराधनो। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितं विहितं वा सर्वमेतच्छमस्व। जय जय करुणावधे श्री महादेव शंभो। जय जय करुणावधे श्री महादेव शंभो। श्री शाम सदाशिवाय नमः। दक्षिण कर्णेन दक्षिण हस्तेन दक्षिण कर्णौ स्पर्शः। सर्वे होतारा सावधाना भवन्तु। दाहिने हाथ से कान छोड़ दीजिए। रहने दे, छोड़ छोड़ छोड़। आहुतिं ददातु। हम बनाए थे, हम नहीं बने। स्वाहा।